दुर्वासन प्रतीकार दशकम्। प्रातर्वैदिककर्मतः तत्तदनु सद्वेदान्तसच्चिन्तया पश्चात् भारतमोक्षधर्मकथया वासिष्ठरामायणात् सायं भागवतार्थतत्त्वकथया रात्रौ निनिद्ययासनात् कालो गच्छतु नः शरीरभरणं प्रारब्धकान्तार्पितम् अज्ञानं त्यज हे मनो मम सदा ब्रह्मात्मसद्भावनात् सङ्कल्पनात् किलानपि यत्यज जगन्मिथ्यात्वसम्भावनात् कामं साधनाश्रम परिध्यानादजस्रं त्यज क्रोधं तु क्षमया सदा जहि बल्लालोभं तु सन्तोषतः जिह्नोपस्थसुखसभ्रमं त्यज मनःपर्यन्तदुःखेक्षणात् पारुष्यं मृदुभाषणात् त्यज वृतालापश्रमं मौनतः दुस्सङ्गं त्यज साधुसङ्गमं बलात् गर्वं तु भङ्गेक्षणात् निन्दा दुःख अनिन्ददेवमुनिर्भिन्निन्दा कथा संस्कृतेः निद्रां सात्विकवस्तुसेवनतया स्वप्नं सदा जागरात् रोगान् जीर्णसिताशनात् दैत्यं महाधैर्यतः अर्थानर्थपरिग्रहं च वृथा संसर्गसन्त्यागतः स्त्री वाञ्छां दोषदर्शनबलात् दुःखं सुखात्मेक्षणात् दारासक्ति मनाधारात् सुतधनासक्तिं त्वनित्यत्वतः स्नेहं मोह विसर्जनात् करुणया नैष्ठुर्यमन्तस्य च औदासीन्यसमाश्रयात्यज सुहृन्मित्रारिदुर्वासना सर्वानर्थकरान् दशेन्द्रियरिपूणे कान्तवासाञ्जहि आलस्यां त्वरया श्रमधिया तन्द्रीं समुत्थानतः भेदभ्रान्त्यभेददर्शनबलातां मिथ्यात्वतः सत्यतां मर्मोक्तिं निजमर्मकर्मकथया क्रोधं स्वस्वाम्येक्षणात् आक्रोशं कुशलोक्तितस्य च मनश्चिन्त्य प्रमादो भयं भूतार्थस्मरणं वृथा भ्रमधिया प्राप्ततुं हानेक्षणात् भव्यार्थव्यसनं सदा व्यज प्रारब्धक्षोद्धेक्षणात् शिष्टाशिष्टजनक्रियां वृथा च कष्टानुसन्धानतः स्नेहाद्वेषमतिं सदा त्यज जनं भस्मांस्तथा संस्मृतेः अध्यात्मादिभवं सदा त्यज मनस्तापं स्वभावेक्षणात् वैषम्यं समभावतः परकथा विक्षेपमक्षोभतः धिक्कारादिभवन्तु दुःखमनिशं तद्योग्यता भावनात् तज्ञातज्ञ शिशून् क्षमस्व कृपया कर्मक्षयाताडनम् आयुर्गच्छति पेटिकामिव जलं सन्त्यज्य देहं जवात् गच्छन्तीन्द्रियशक्तयोऽपि कुलटा यद्वन्नरं निर्धनं प्रज्ञां गच्छति दावदाह समये नीडं मृगी पक्षिवत् ज्ञात्वा सर्वरमाश्रयमात्म पदवीं देहवृता मां कृताः धैर्ये रावत शान्तिधेनुदमना मन्दारवृक्षं सदा मैत्र्यादप्सरसं विवेकतुरगं सन्तोषचिन्तामणिम् आत्मज्ञानमहामृतं समरसं वैराग्यचन्द्रोदयं वेदान्तार्णवमाश्रयन्ननुदिनं सेवस्वमुक्तिश्रियं प्रसादादृक्षिणामूर्तेः श्रुत्याचार्यः प्रसादतः दुर्वासना प्रतीकारदशकं रचितं मया इति स्वामी विद्यारण्यविरचितं दुर्वासना प्रतीकारदशकं सम्पूर्णम्।